ओम नमो भगवते वासुदेवाय। अथ पंचमोऽध्यायः। सूत उवाच पितर्युपरते तेन जननी ताडिता भृशं क्व वित्तं तिष्ठति ब्रूहि हनिष्ये लत्तया न चेत् इति तद्वाक्यसंत्रासा जनन्या पुत्रदुःखतः कूपे पातः कृतो रात्रौ तेन सा निधनं गता। गोकर्णस्तीर्थयात्रार्थं निर्गतो योगसंस्थितः न दुःखं न सुखं तस्य न वैरी नापि बान्धवः। धुन्धुकारी गृहे तिष्ठत् पञ्चपण्यवधूवृतः अत्युग्रकर्मकर्ता च तत्पोषणविमूढधीः। एकदा कुलटास्तास्तु भूषणान्यभिलिप्सवः तदर्थं निर्गतो गेहात् कामान्धो मृत्युमस्मरन् यतस्ततश्च संहृत्य वित्तं वेश्म पुनर्गतः ताभ्यो यच्छत् सुवस्त्राणि भूषणानि कियन्ति च बहुवित्तचयं दृष्ट्वा रात्रौ नार्यो व्यचारयन् चौर्यं करोत्यसौ नित्यमतो राजा ग्रहीष्यति वित्तं हृत्वा पुनश्चैनं मारयिष्यति निश्चितम् अतोऽर्थगुप्तये गूढमस्माभिः किं न हन्यते निहत्यैनं गृहीत्वार्थं यास्यामो यत्र कुत्रचित् इति ता निश्चयं कृत्वा सुप्तं सम्बध्य रश्मिभिः पाशं कंठे निधायास्य तन्मृत्युमुपचक्रमुः त्वरितं नममारासौ चिन्तायुक्तास्तदा भवन् तप्ताङ्गारसमूहांश्च तन्मुखे हि विचिक्षिपुः अग्निज्वालातिदुःखेन व्याकुलो निधनं गतः तं देहं मुमुचुर्गर्ते प्रायः साहसिका स्त्रियः न ज्ञातं तद्रहस्यं तु केनापीदं तथैव च लोकैः पृष्टा वदन्ति स्म दूरं यातः प्रियो हि नः आगमिष्यति वर्षेऽस्मिन् वित्तलोभविकर्षितः स्त्रीणां नैव तु विश्वासं दुष्टानां कारयेत् बुधः विश्वासे यः स्थितो मूढः स दुःखैः परिभूयते सुधामयं वचो यासां कामिनां रसवर्धनं हृदयं क्षुरधाराभं प्रियः को नाम योषितां संहृत्य वित्तं तायाता कुलटा बहुभर्त्रिकाः धुन्धुकारी बभूवाथ महान् प्रेतः कुकर्मतः वात्यारूपधरो नित्यं धावन् दशदिशोऽन्तरम् शीतातपपरिक्लिष्टो निराहारः पिपासितः न लेभे शरणं क्वापि हा दैवेति मुहुर्वदन् कियत्कालेन गोकर्णो मृतं लोकादबुध्यत अनाथं तं विदित्वैव गया श्राद्धमचीकरत् यस्मिन् तीर्थे तु संयाति तत्र श्राद्धमवर्तयत् एवं भ्रमन् स गोकर्णः स्वपुरं समुपेयिवान् रात्रौ गृहाङ्गणे स्वप्तुमागतो लक्षितः परैः तत्र सुप्तं स विज्ञाय धुन्धुकारी स्वबान्धवं निशीथे दर्शयामास महारौद्रतरं वपुः सकृन्मेष सकृद्धस्ति सकृच्च महिषोऽभवत् सकृदिन्द्रः सकृच्चाग्निः पुनश्च पुरुषोऽभवत् वैपरीत्यमिदं दृष्ट्वा गोकर्णो धैर्यसंयुतः अयं दुर्गतिकः कोऽपि निश्चित्याथ तमब्रवीत् गोकर्ण उवाच कस्त्वमुग्रतरो रात्रौ कुतो यातो दशामि मां किं वा प्रेतः पिशाचो वा राक्षसोऽसीति शंसनः सूत उवाच एवं पृष्टस्तदा तेन रुरोदोच्चैः पुनः पुनः अशक्तो वचनोच्चारे संज्ञामात्रं चकारः ततोऽञ्जलौ जलं कृत्वा गोकर्णस्तमुदैरयत् तत्सेकहतपापोऽसौ प्रवक्तुमुपचक्रमे प्रेत उवाच अहं भ्राता त्वदीयोऽस्मि धुन्धुकारीति नामतः स्वकीयेनैव दोषेण ब्रह्मत्वं नाशितं मया कर्मणो नास्ति संख्या मे महाज्ञाने विवर्तिनः लोकानां हिंसकस्सोऽहं स्त्रीभिर्दुःखेन मारितः अतः प्रेतत्वमापन्नो दुर्दशां च वहाम्यहं वाताहारेण जीवामि दैवाधीनफलोदयात् अहो बन्धो कृपासिन्धो भ्रातर्मामाशु मोचय गोकर्णो वचनं श्रुत्वा तस्मै वाक्यमथाब्रवीत् गोकर्ण उवाच त्वदर्थं तु गया पिण्डो मया दत्तो विधानतः तत्कथं नैव मुक्तोऽसि ममाश्चर्यमिदं महत् गया श्राद्धान्न मुक्तिश्चेदुपायो नापरस्त्विह किं विधेयं मया प्रेत तत्त्वं वद सविस्तरं प्रेत उवाच गया श्राद्धशतेनापि मुक्तिर्मे न भविष्यति उपायमपरं कञ्चित् त्वं विचारय साम्प्रतम् इति तद्वाक्यमाकर्ण्य गोकर्णो विस्मयं गतः शतश्राद्धैर्न मुक्तिश्चेदसाध्यं मोचनं तव इदानीं तु निजं स्थानमातिष्ठ प्रेतनिर्भयः त्वन्मुक्तिसाधकं किञ्चिदाचरिष्ये विचार्य च धुन्धुकारी निजस्थानं तेनादिष्टस्ततो गतः गोकर्णश्चिन्तयामास तां रात्रिं न तदध्यगात्
प्रातस्तमागतं दृष्ट्वा लोकाः प्रीत्या समागताः। तत्सर्वं कथितं तेन यज्जातं च यथा निशि। विद्वांसो योगनिष्ठाश्च ज्ञानिनो ब्रह्मवादिनः तन्मुक्तिं नैव ते पश्यन्तः शास्त्रसञ्चयान्। ततः सर्वैः सूर्यवाक्यं तन्मुक्तौ स्थापितं परं। गोकर्णस्तम्भनं चक्रे सूर्यवेगस्य वै तदा। तुभ्यं नमो जगत्साक्षिन् ब्रूहि मे मुक्तिहेतुकम्। तच्छ्रुत्वा दूरतः सूर्यः स्फुटमित्यभ्यभाषत। श्रीमद्भागवतान्मुक्तिसप्ताहं वाचनं कुरु इति सूर्यवचः सर्वैर्धर्मरूपं तु विश्रुतं। सर्वे ब्रुवन् प्रयत्नेन कर्तव्यं सुकरं त्विदं। गोकर्णो निश्चयं कृत्वा वाचनार्थं प्रवर्तितः। तत्र संश्रवणार्थाय देशग्रामाज्जना ययुः। पङ्ग्वन्धवृद्धमन्दाश्च तेऽपि पापक्षयाय वै। समाजस्तु महान् जातो देवविस्मयकारकः। यदैवासनमास्थाय गोकर्णो कथयत् कथां। सप्रेतोऽपि तदायातः स्थानं पश्यन्नितस्ततः। सप्तग्रन्थियुतं तत्रापश्यत् कीचकमुच्छ्रितं। तन्मूलच्छिद्रमाविश्य श्रवणार्थं स्थितो यसौ। वातरूपी स्थितिं कर्तुमशक्तो वंशमाविशत्। वैष्णवं ब्राह्मणं मुख्यं श्रोतारं परिकल्प्य सः प्रथमस्कन्धतः स्पष्टमाख्यानं धेनुजोऽकरोत्। दिनान्ते रक्षिता गाथा तदा चित्रं बभूवः। वंशैकग्रन्थिभेदोऽभूत् सशब्दं पश्यतां सतां। द्वितीयेऽन्नितथा सायं द्वितीयग्रन्थिभेदनं। तृतीयेऽन्नितथा सायं तृतीयग्रन्थिभेदनम्। एवं सप्तदिनैश्चैव सप्तग्रन्थिविभेदनं कृत्वा सद्वादशस्कन्धश्रवणात् प्रेततां जहौ। दिव्यरूपधरो जातस्तुलसीदाममण्डितः। पीतवासा घनश्यामो मुकुटीकुण्डलान्वितः। न नाम भ्रातरं सद्यो गोकर्णमिति चाब्रवीत्। त्वयाहं मोचितो बन्धो कृपया प्रेतकश्मलात्। धन्या भागवती वार्ता प्रेतपीडा विनाशिनी। सप्ताहोऽपि तथा धन्यः कृष्णलोकफलप्रदः। कम्पन्ते सर्वपापानि सप्ताहश्रवणे स्थिते। अस्माकं प्रलयं सद्यः कथा चेयं करिष्यति। आर्द्रं शुष्कं लघुस्थूलं वाङ्मनः कर्मभिकृतं। श्रवणं विदहेत् पापं पावकः समिधो यथा। अस्मिन् वै भारते वर्षे सूर्यभिर्देव संसदि। अकथाश्राविणां पुंसां निष्फलं जन्म कीर्तितं। किं मोहतो रक्षितेन सुपुष्टेन बलीयसा। अध्रुवेण शरीरेण शुकशास्त्रकथां विना। अस्थिस्तम्भं स्नायुबद्धं मांसशोणितलेपितं। चर्मावनद्धं दुर्गन्धं पात्रं मूत्रपुरीशयोः। जराशोकविपाकार्तं रोगमन्दिरमातुरं। दुष्पूरं दुर्धरं दुष्टं सदोषं क्षणभङ्गुरं। कृमिविद्भस्मसंज्ञान्तं शरीरमिति वर्णितं। अस्थिरेण स्थिरं कर्म कुतोऽयं साधयेन्न हि। यत्प्रातः संस्कृतं चान्नं सायं तच्च विनश्यति। तदीयरससम्पुष्टे काये का नाम नित्यता। सप्ताहश्रवणाल्लोके प्राप्यते निकटे हरिः। अतो दोषनिवृत्त्यर्थमेतदेव हि साधनं। बुद्बुदा इव तोयेषु मशका इव जन्तुषु। जायन्ते मरणायैव कथाश्रवणवर्जिताः। जडस्य शुष्कवंशस्य यत्र ग्रन्थिविभेदनं। चित्रं किमुत दाचित्तग्रन्थिभेदः कथाश्रवात्। भिद्यते हृदयग्रन्थिश्छिद्यन्ते सर्वसंशयाः। क्षीयन्ते चास्य कर्माणि सप्ताहश्रवणे कृते। संसारकर्दमालेप प्रक्षालनपटीयसि। कथातीर्थे स्थिते चित्ते मुक्तिरेव बुधैः स्मृता। एवं ब्रुवति वै तस्मिन् विमानमागमत्तदा। वैकुण्ठवासिभिर्युक्तं प्रस्फुरद्दीप्तिमण्डलं। सर्वेषां पश्यतां भेजे विमानं धुन्धुलीसुतः। विमाने वैष्णवान् वीक्ष्य गोकर्णो वाक्यमब्रवीत्। गोकर्ण उवाच अत्रैव बहवः सन्ति श्रोतारो मम निर्बलाः। आनीतानि विमानानि न तेषां युगपत्कुतः। श्रवणं समभागेन सर्वेषां इह दृश्यते। फलभेदः कुतो जातः प्रब्रुवन्तु हरिप्रियाः। हरिदासा ऊचुः श्रवणस्य विभेदेन फलभेदोऽत्र संस्थितः। श्रवणं तु कृतं सर्वैर्न तथा मननं कृतं। फलभेदस्ततो जातो भजनादपि मानद। सप्तरात्रमुपोष्यैव प्रेतेन श्रवणं कृतं। मननादि तथा तेन स्थिरचित्ते कृतं भृशम्। अदृढं च हतं ज्ञानं प्रमादेन हतं श्रुतं। संदिग्धो हि हतो मन्त्रो व्यग्रचित्तो हतो जपः। अवैष्णवो हतो देशो हतं श्राद्धमपात्रकम्। हतमश्रोत्रिये दानमनाचारं हतं कुलं।
विश्वासो गुरुवाक्येषु स्वस्मिन् दीनत्वभावना मनोदोषजयश्चैव कथायां निश्चला मतिः एवमादिकृतं चेत् स्यात् तदा वै श्रवणे फलं पुनः श्रवान्ते सर्वेषां वैकुण्ठे वसतिर्ध्रुवं गोकर्ण तव गोविन्दो गोलोकं दास्यति स्वयम् एवमुक्त्वा ययुः सर्वे वैकुण्ठं हरिकीर्तनाः श्रावणे मासि गोकर्ण कथामुचे तथा पुनः सप्तरात्रवतीं भूय श्रवणं तैः कृतं पुनः कथा समाप्तौ यज्जातं श्रूयतां तच्च नारद विमानैः सह भक्तैश्च हरिराविर्बभूवः जयशब्दा नमः शब्दास्तत्रासन् बहवस्तदा पाञ्चजन्यध्वनिं चक्रे हर्षात् तत्र स्वयं हरिः गोकर्णं तु समालिङ्ग्याकरोत् स्वसदृशं हरिः श्रोत्रीनन्यान् घनश्यामान् पीतकौशेयवाससः किरीटिनः कुण्डलिनस्तथा चक्रे हरिक्षणात् तद्ग्रामे ये स्थिता जीवा आश्वचाण्डालजातयः विमाने स्थापितास्तेऽपि गोकर्णकृपया तदा प्रेषिता हरिलोके ते यत्र गच्छन्ति योगिनः गोकर्णेन स गोपालो गोलोकं गोपवल्लभं कथाश्रवणतः प्रीतो निर्ययौ भक्तवत्सलः अयोध्यावासिनः पूर्वं यथा रामेण सङ्गताः तथा कृष्णेन ते नीता गोलोकं योगिदुर्लभं यत्र सूर्यस्य सोमस्य सिद्धानां न गतिः कदा तं लोकं हि गतास्ते तु श्रीमद्भागवतश्रवात् ब्रूमोऽत्र ते किं फलवृन्दमुज्ज्वलं सप्ताहयज्ञेन कथासु सञ्चितं कर्णेन गोकर्णकथाक्षरो यैः पीतश्च ते गर्भगतान् भूयः वाताम्बुपर्णाशनदेहशोषणैस्तपोभिरुग्रैश्चिरकालसञ्चितैः योगैश्च संयान्ति न तां गतिं वै सप्ताहगाथाश्रवणेन यान्ति याम् इतिहासमिमं पुण्यं शाण्डिल्योऽपि मुनीश्वरः पठते चित्रकूटस्थो ब्रह्मानन्दपरिप्लुतः आख्यानमेतत्परमं पवित्रं श्रुतं सकृद्वै विदहेदघौगं श्राद्धे प्रयुक्तं पितृतृप्तिमावहेन् नित्यं सुपाठाद पुनर्भवं च ओम स्वस्ति श्री पद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये गोकर्णमोक्षवर्णनं नाम पंचमोऽध्यायः। श्रीकृष्णार्पणमस्तु। नमोऽस्तु ते महायोगिन् प्रपन्नमनुषाधिमां यथा त्वच्चरणां भोजे रतिः स्यादनपायिनी। ओम नमो भगवते वासुदेवाय। अथ षष्ठोऽध्यायः। कुमारा ऊचुः अथ ते सम्प्रवक्ष्यामः सप्ताहश्रवणे विधिं सहायैर्वसुभिश्चैव प्रायसाध्यो विधिस्मृतः। दैवज्ञं तु समाहूय मुहूर्तं पृच्छयत्नतः विवाहे यादृशं वित्तं तादृशं परिकल्पयेत्। नभस्याश्विनोर्जौ च मार्गशीर्षः शुचिर्नभाः एते मासा कथारम्भे श्रोत्रीणां मोक्षसूचकाः। मासानां विप्रहेयानि त्यानि त्याज्यानि सर्वथा सहायाश्चेतरे तत्र कर्तव्याः सोद्यमाश्च ये। देशे देशे तथा सेयं वार्ता प्रेष्या प्रयत्नतः भविष्यति कथा चात्र आगन्तव्यं कुटुम्बिभिः। दूरे हरिकथा केचित् दूरे चाच्युतकीर्तनाः स्त्रियः शूद्रादयो ये च तेषां बोधो यतो भवेत्। देशे देशे विरक्ता ये वैष्णवाः कीर्तनोत्सुकाः तेष्वेव पत्रं प्रेष्यञ्च तल्लेखनमितीरितं। सतां समाजो भविता सप्तरात्रं सुदुर्लभः अपूर्वरसरूपैव कथा चात्र भविष्यति। श्रीभागवतपीयूषपानाय रसलम्पटाः भवन्तश्च तथा शीघ्रमायातः प्रेमतत्पराः। नावकाशः कदाचिच्चेत् दिनमात्रं तथापि तु सर्वथा गमनं कार्यं क्षणोत्रैव सुदुर्लभः। एवमाकारणं तेषां कर्तव्यं विनयेन च आगन्तुकानां सर्वेषां वासस्थानानि कल्पयेत्। तीर्थे वापि वने वापि गृहे वा श्रवणं मतं विशाला वसुधा यत्र कर्तव्यं तत्कथास्थलं। शोधनं मार्जनं भूमेर्लेपनं धातुमण्डनं गृहोपस्करमुद्धृत्य गृहकोणे निवेशयेत्। अर्वाक्पञ्चाहतो यत्नादास्तीर्णानि प्रमेलयेत्। कर्तव्यो मण्डपः प्रोच्चैः कदलीखण्डमण्डितः फलपुष्पदलैर्विश्वग्वितानेन विराजितः। चतुर्दिक्षु ध्वजारोपो बहुसम्पद्विराजितः। ऊर्ध्वं सप्तैव लोकाश्च कल्पनीयाः सविस्तरं तेषु विप्रा विरक्ताश्च स्थापनीया प्रबोध्य च। पूर्वं तेषामासनानि कर्तव्यानि यथोत्तरं वक्तुश्चापि तदा दिव्यमासनं परिकल्पयेत्। उदङ्मुखो भवेद् वक्ता श्रोता वै प्राङ्मुखस्तदा
प्राङ्मुखश्चेत् भवेद्वक्ता श्रोता चोदङ्मुखस्तदा अथवा पूर्वदिग्गेया पूज्यपूजकमध्यतः श्रोतॄणामागमे प्रोक्ता देशकालादिको विदैः विरक्तो वैष्णवो विप्रो वेदशास्त्रविशुद्धिकृत् दृष्टान्तकुशलो धीरो वक्ता कार्योति निःस्पृहः अनेकधर्मविभ्रान्ताः स्त्रैणाः पाखण्डवादिनः शुकशास्त्रकथोच्चारे त्याज्यास्ते यदि पंडिताः वक्तुः पार्श्वे सहायार्थमन्यस्थाप्यस्तथावितः पंडितः संशयच्छेत्ता लोकबोधनतत्परः वक्त्रा क्षौरं प्रकर्तव्यं दिनादरवाग्व्रताप्तये अरुणोदये सौ निर्वर्त्य शौचं स्नानं समाचरेत् नित्यं संक्षेपतः कृत्वा सन्ध्याद्यं स्वं प्रयत्नतः कथा विघ्नविघाताय गणनाथं प्रपूजयेत् पितॄन् संतर्प्य शुद्ध्यर्थं प्रायश्चित्तं समाचरेत् मण्डलं च प्रकर्तव्यं तत्र स्थाप्यो हरिस्तथा कृष्णमुद्दिश्य मन्त्रेण चरेत् पूजाविधिं क्रमात् प्रदक्षिणनमस्कारान् पूजान्ते स्तुतिमाचरेत् संसारसागरे मग्नं दीनं मां करुणानिधे कर्ममोहगृहीताङ्गं मामुद्धर भवार्णवात् श्रीमद्भागवतस्यापि ततः पूजा प्रयत्नतः कर्तव्या विधिना प्रीत्या धूपदीपसमन्विता ततस्तु श्रीफलं धृत्वा नमस्कारं समाचरेत् स्तुतिः प्रसन्नचित्तेन कर्तव्या केवलं तदा श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे मनोरथो मदीयोऽयं सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यो दासोऽहं तव केशव एवं दीनवचः प्रोच्य वक्तारं चाथ पूजयेत् सम्भूष्य वस्त्रभूषाभिः पूजान्ते तं च संस्तवेत् शुकरूपप्रबोधज्ञ सर्वशास्त्रविशारद एतत् कथाप्रकाशेन मदज्ञानं विनाशय तदग्रे नियमः पश्चात् कर्तव्यः श्रेयसे मुदा सप्तरात्रं यथाशक्त्या धारणीयः स एव हि वर्णं पञ्चविप्राणां कथाभङ्गनिवृत्तये कर्तव्यं तैर्हरेर्जाप्यं द्वादशाक्षरविद्यया ब्राह्मणान् वैष्णवांश्चान्यान्स्तथा कीर्तनकारिणः नत्वा सम्पूज्य दत्ताज्ञः स्वयमासनमाविशेत् लोकवित्तधनागार पुत्रचिन्तां युधस्य च कथाचित्तः शुद्धमतिः स लभेत् फलमुत्तमम् आसूर्योदयमारभ्य सार्धत्रिप्रहरान्तकं वाचनीया कथा सम्यक् धीरकण्ठं सुधीमता कथाविरामः कर्तव्यो मध्याह्ने घटिकाद्वयं तत्कथामनुकार्यं वै कीर्तनं वैष्णवैस्तदा मलमूत्रजयार्थं हि लघ्वाहारः सुखावहः हविष्यान्नेन कर्तव्यो ह्येकवारं कथार्थिना उपोष्य सप्तरात्रं वै शक्तिश्चेत् शृणुयात्तदा कृतपानं पयःपानं कृत्वा वै शृणुयात् सुखं फलाहारेण वा भाव्यमेकभुक्तेन वा पुनः सुखसाध्यं भवेद्यत्तु कर्तव्यं श्रवणाय तत् भोजनं तु वरं मन्ये कथाश्रवणकारकं नोपवासो वरः प्रोक्तः कथा विघ्नकरो यदि सप्ताहव्रतीनां पुंसां नियमान् शृणु नारद विष्णुदीक्षाविहीनानां नाधिकारः कथाश्रवे ब्रह्मचर्यमदः सुप्तिः पत्रावल्यां च भोजनं कथासमाप्तौ भुक्तिं च कुर्यान्नित्यं कथाव्रती द्विदलं मधुतैलं च गरिष्ठान्नं तथैव च भावदुष्टं पर्युषितं जह्यान्नित्यं कथाव्रती कामं क्रोधं मदं मानं मत्सरं लोभमेव च दम्भं मोहं तथा द्वेषं दूरयेच्च कथाव्रती वेदवैष्णवविप्राणां गुरुगोव्रतीनां तथा स्त्रीराजमहतां निन्दां वर्जयेद्यः कथाव्रती रजस्वलान्त्यजम्लेच्छ पतितव्रात्यकैस्तथा द्विजद्वेदबाह्यैश्च न वदेद्यः कथाव्रती सत्यं शौचं दयां मौनमार्जवं विनयं तथा उदारमानसं तद्वदेवं कुर्यात् कथाव्रती दरिद्रश्च क्षयीरोगी निर्भाग्यः पापकर्मवान् अनपत्यो मोक्षकामः शृणुयाच्च कथामिमाम् अपुष्पा काकवन्ध्या च वन्ध्याया च मृतार्भका स्रवद्गर्भा च या नारी तया श्राव्या प्रयत्नतः एतेषु विधिना श्रावे तदक्षयतरं भवेत् अत्युत्तमा कथा दिव्या कोटियज्ञफलप्रदा एवं कृत्वा व्रतविधिमुद्यापनमथाचरेत् जन्माष्टमी व्रतमिव कर्तव्यं फलकाङ्क्षिभिः अकिञ्चनेषु भक्तेषु प्रायो नोद्यापनाग्रहः श्रवणेनैव पूतास्ते निष्कामा वैष्णवायतः एवं नगाः यज्ञेऽस्मिन् समाप्ते श्रोतृभिस्तदा पुस्तकस्य च वक्तुश्च पूजाकार्याति भक्तितः
प्रसादतुलसीमाला श्रोतृभ्यश्चाथ दीयतां मृदङ्गताललितं कर्तव्यं कीर्तनं ततः जयशब्दं नमः शब्दं शङ्खशब्दं च कारयेत् विप्रेभ्यो याचकेभ्यश्च वित्तमन्नं च दीयतां विरक्तश्चेद्भवेत् श्रोता गीतावाच्या परे हनि गृहस्थश्चेत् तदा होमः कर्तव्यः कर्मशान्तये प्रतिश्लोकं तु जुहुयाद्विदिना दशमस्य च पायसं मधुसर्पिश्च तिलान्नादिकसंयुतम् अथवा हवनं कुर्यात् गायत्र्या सुसमाहितः तन्मयत्वात् पुराणस्य परमस्य च तत्त्वतः होमाशक्तौ बुधो हौम्यं दद्यात् तत्फलसिद्धये नानाच्छिद्रनिरोधार्थं न्यूनताधिकतानयोः दोषयोपशमार्थं च पठेन्नाम सहस्रकं तेन स्यात् सफलं सर्वं नास्त्यस्मादधिकं यतः 12 ब्राह्मणान् पश्चात् भोजयेन्मधुपायसैः दद्यात् सुवर्णं धेनुं च व्रतपूर्णत्वहेतवे शक्तौ फलत्रयमितं स्वर्णसिंहं विधाय च तत्रास्य पुस्तकं स्थाप्यं लिखितं ललिताक्षरं सम्पूज्यावाहनाद्यैस्तद् उपचारैः सदक्षिणं वस्त्रभूषणगन्धाद्यैः पूजिताय यतात्मने आचार्याय सुधीर्दत्वा मुक्तः स्यात् भवबन्धनैः एवं कृते विधाने च सर्वपापनिवारणे फलदं स्यात् पुराणं तु श्रीमद्भागवतं शुभं धर्मकामार्थमोक्षाणां साधनं स्यान्न संशयः कुमारा ऊचुः इति ते कथितं सर्वं किं भूयः श्रोतुमिच्छसि श्रीमद्भागवतेनैव भुक्तिमुक्तिकरे स्थिते सूत उवाच इत्युक्त्वा ते महात्मानः प्रोचुर्भागवतीं कथां सर्वपापहरां पुण्यां भुक्तिमुक्तिप्रदायिनीं शृण्वतां सर्वभूतानां सप्ताहं नियतात्मनां यथा विधि ततो देवं तुष्टुवुः पुरुषोत्तमं तदन्ते ज्ञानवैराग्यभक्तीनां पुष्टता परा तारुण्यं परमं चाभूत् सर्वभूतमनोहरं नारदस्य कृतार्थो भूत् सिद्धे स्वीये मनोरथे पुलकीकृतसर्वाङ्गः परमानन्दसंभृतः एवं कथां समाकर्ण्य नारदो भगवत्प्रियः प्रेमगद्गदया वाचा तानुवाच कृताञ्जलिः नारद उवाच धन्योऽस्म्यनुगृहीतोऽस्मि भवद्भिः करुणापरैः अद्य मे भगवान् लब्धः सर्वपापहरो हरिः श्रवणं सर्वधर्मेभ्यो वरं मन्ये तपोधनाः वैकुण्ठस्थो यतः कृष्णश्रवणाद्यस्य लभ्यते सूत उवाच एवं ब्रुवति वै तत्र नारदे वैष्णवोत्तमे परिभ्रमन् समायातः शुको योगेश्वरस्तदा तत्राययौ षोडशवार्षिकस्तदा व्यासात्मजो ज्ञानमहाब्धिचन्द्रमाः कथावसाने निजलाभपूर्णः प्रेम्णा पठन् भागवतं शनैः शनैः दृष्ट्वा सदस्या परमोरुतेजसं सद्य समुत्थाय दुर्महासनं प्रीत्या सुरर्षिस्तमपूजयत् सुखं स्थितो वदत् संशृणुतामलां गिरं श्रीशुक उवाच निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः धर्मः प्रोज्जितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात् श्रीमद्भागवतं पुराणतिलकं यद्वैष्णवानां धनं यस्मिन् पारमहंस्यमेवममलं ज्ञानं परं गीयते यत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यमाविष्कृतं तच्छृण्वन् प्रपठन् विचारणपरो भक्त्या विमुच्येन्नरः स्वर्गे सत्ये च कैलासे वैकुण्ठे नास्त्ययं रसः अतः पिबन्तु सद्भाग्या मामा मुञ्चत कर्हिचित् सूत उवाच एवं ब्रुवाणे सति बादरायणौ मध्ये सभायां हरिराविरासीत् प्रह्लादबल्युद्धवफाल्गुनादिभिर्वृतः सुरर्षिस्तमपूजयच्च तान् दृष्ट्वा प्रसन्नं महदासने हरिं ते चक्रिरे कीर्तनमग्रतस्तदा भवो भवान्या कमलासनस्तु तत्रागमत्कीर्तनदर्शनाय प्रह्लादस्तालधारी तरलगतितया चोद्धवः कांस्यधारी वीणाधारी सुरर्षिः स्वरकुशलतया रागकर्तार्जुनोऽभूत्
इंद्रो वादीन् मृदंगम जय जय सुकराः कीर्तने ते कुमारा यत्राग्रे भाववक्ता सरसरचनया व्यासपुत्रो बभूव ननर्तमध्ये त्रिकमेव तत्र भक्त्यादिकानां नटवत्सु तेजसाम् अलौकिकं कीर्तनमेतदीक्ष्य हरिः प्रसन्नोऽपि वचो ब्रवीत् तत् मत्तो वरं भाववृताद्वृणुध्वं प्रीतः कथा कीर्तनतोऽस्मि साम्प्रतं श्रुत्वेति तद्वाक्यमतिप्रसन्नाः प्रेमार्द्रचित्ता हरिमुचिरे ते नगाः गाथासु च सर्वभक्तैरेभिस्त्वया भाव्यमिति प्रयत्नात् मनोरथोऽयं परिपूरणीयस्तथेति चोक्त्वान्तरधीयताच्युतः ततो नमत्तच्चरणेषु नारदस्तथा शुकादीनपि तापसांश्च अथ प्ररिष्टा परिनष्टमोहाः सर्वे ययुः पीतकथामृतास्ते भक्तिसुताभ्यां सह रक्षिता सा शास्त्रे स्वकीयेऽपि तदा शुकेन अतो हरिर्भागवतस्य सेवनाच्चित्तं समायाति हि वैष्णवानां दारिद्र्यदुःखज्वरदाहितानां मायापिशाची परिमर्दितानां संसारसिन्धौ परिपातितानां क्षेमाय वै भागवतं प्रगर्जति। शौनक उवाच शुकेनोक्तं कदा राज्ञे गोकर्णेन कदा पुनः सुरर्षये कदा ब्राह्मैश्छिन्दि मे संशयं त्विमं। सूत उवाच आकृष्णनिर्गमात्रिंशत् वर्षाधिकगते कलौ नवमीतो नभस्ये च कथारम्भं शुकोऽकरोत् परीक्षितश्रवणान्ते च कलौ वर्षशतद्वये शुद्धे शुचौ नवम्यां च धेनुजो कथयत् कथां तस्मादपि कलौ प्राप्ते 30 वर्षगते सति ऊचुरूर्जे सिते पक्षे नवम्यां ब्रह्मणः सुताः इत्येतत्ते समाख्यातं यत्पृष्टोऽहं त्वया नघ कलौ भागवती वार्ता भवरोगविनाशिनी कृष्णप्रियं सकलकल्मषनाशनं च मुक्त्येकहेतुमिह भक्तिविलासकारी सन्तः कथानकमिदं पिबतादरेण लोके हि तीर्थपरिशीलनसेवया किं स्वपुरुषमपि वीक्ष्य पाशहस्तं वदति यमः किल तस्य कर्णमूले परिहर भगवत्कथा सुमत्तान् प्रभुरहमन्यनृणां न वैष्णवानाम् असारे संसारे विषय विषसंगाकुलधियः क्षणार्धं क्षेमार्थं पिबत सुखगाथा तुलसुधाम् किमर्थं व्यर्थं भो व्रजथ कुपथे कुत्सितकथे परीक्षित साक्षी यत् श्रवणगतमुक्त्युक्तिकथने रसप्रवाह संस्थेन श्रीशुकेनेरिता कथा कंठे संबध्यते येन स वैकुण्ठप्रभुर्भवेत् इति च परमगुह्यं सर्वसिद्धान्तसिद्धं सपदि निगदितं ते शास्त्रपुञ्जं विलोक्य जगति सुखकथा तो निर्मलं नास्ति किंचित् पिब परसुखहेतोर्द्वादशस्कन्धसारम् एतां यो नियततया शृणोति भक्त्या यश्चैनां कथयति शुद्धवैष्णवाग्रे तौ सम्यक् विधिकरणात् फलं लभेते याथार्थ्यान्न हि भुवने किमप्यसाध्यम् एतां यो नियततया शृणोति भक्त्या यश्चैनां कथयति शुद्धवैष्णवाग्रे तौ सम्यक् विधिकरणात् फलं लभेते याथार्थ्यान्न हि भुवने किमप्यसाध्यम्। ओम स्वस्ति श्री पद्मपुराणे उत्तरखंडे श्रीमद्भागवत महात्म्ये श्रवण